जय श्री कृष्ण. ऑलिम्पियाड 2025साठी मी गीतेचा 9वा अध्याय म्हणत आहे. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ नवमोऽध्यायः. श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्. राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्. अश्रद्धधानः पुरुषा धर्मस्यास्य परन्तप अप्राप्यं मां निवर्तन्ते मृत्युसंसारवर्त्मनि. मया ततविदं व्यक्तसर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम्. भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय. सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम्. कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्. प्रकृतिं समवष्टभ्य विसृजामि पुनः पुनः. भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय. उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्. हेतुनानेन कौन्तेय जगद्विपरिवर्तते. अवजानन्ति मां मूढां मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम्. मोघाशामोघकर्माणो मोघज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः. महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्तनन्यमनसो ज्ञात्वा भूतादिमव्ययम्. सततं कीर्तयन्तो मां यतन्तं दृढव्रताः नमस्सन्तस्य मां भक्ता नित्ययुक्ता उपासते. ज्ञानयज्ञेन चापन्ये यजन्तो मामुपासते. एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम्. अहं क्रतुरहं यज्ञः सदाहमहमौषधम्. मन्त्रोऽहमहं